समर्पयेति हृदयनियत साश्वतीं श्री हरे नमः। सबैजनाले भन्नु है त मैले भनेको छु भवे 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 यथा भक्तिः पादयोः तव जायते तथा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभो। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय।